वेङ्कटनाथगणेशस्तोत्रम्। नारदोवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामादसिद्धये। प्रथमं वक्रतुण्डं च येदं तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादश एतानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकारकं प्रभो। विद्याद्रि लभते पुत्रान् मोक्षाद्रि लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिरास्मै फलं लभेत्। संवत्सरेण सिद्धं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे वेङ्कटनाथगणेशस्तोत्रं सम्पूर्णम्।